सनातन महाद्रुमा नम्म हेम्मेय सनातन संस्कृतिय वाहिनी श्रीमान वेंकट नाथार्यह कवितार केसरी वेदांताचार्य वरियों में सन्निधत्ताम श्रीमान वेंकटनाथ आर्यह कवि तारकीक केserverId वेदांताचार्य वदियोमे सन्निधक्तां सदा हृदि अहम मदरक्षण भरो मदरक्षण फलम तथा नमः श्रीपते रेवेद्य आत्मनम् निक्षिपेद् बुधह यस्याम्य किञ्चन श्रीमन् अनुकूलोन्यवर्जितः विश्वासप्रार्थनापूर्वम् पूर्वम् आत्मरक्षाभरं त्वयि स्वामी स्वशेषं स्ववशं स्वभरत्वेन निर्भरं स्वदत्तस्वधिया स्वार्थं स्वस्मिन् यस्यति मां स्वयम् श्रीमन्नभीष्टवरद त्वामस्मि शरणं गतः एतद्देहावसाने मां त्वत्पादं प्रापयस्वयं त्वच्छेषत्वे स्थिरधियं त्वत्प्राप्येकप्रयोजनं निषिद्धकाम्यरहितं कुरुमां नित्यकिङ्करम् देवीभूषणहेत्यादिजुष्टस्य भगवंस्तव नित्यं निरपराधेषु कैङ्कर्येषु नियुङ्क्ष्व मां मां मदीयं च निखिलं चेतनाचेतनात्मकं स्वकैङ्कर्योपकरणं वरदस्वीकुरु स्वयं त्वदेकरक्ष्यस्य मम त्वमेव करुणाकर न प्रवर्तय पापानि प्रवृत्तानि निवर्तय अकृत्यानां च करणं कृत्यानां वर्जनं च मे क्षमस्व निखिलं देव प्रणतार्तिहरप्रभो श्रीमान्नियतपञ्चाङ्गं मद्रक्षणभरार्पणं अचीकरत् स्वयं स्वस्मिन् अतोऽहमिह निर्भरः श्रीमानियतपञ्चाङ्गं मद्रक्षणभरार्पणम् अचीकरत् स्वयं स्वस्मिन् अतोऽहमिह निर्भरः कविताकिकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय ವೇದಾಂತ ಗುರವೇ ನಮಃ ಕವಿತಾರ್ಕಿಕ ಸಿಂಹಾಯ ಕಲ್ಯಾಣ ಗುಣಶಾಲಿನೆ ಶ್ರೀಮತೆ ವೆಂಕಟೇಶಾಯ ವೇದಾಂತ ಗುರವೇ ನಮಃ ಧನ್ಯವಾದಗಳು ಹೆಚ್ಚಿನ ವಿಡಿಯೋ ಅಪ್ಡೇಟ್ಗಳಿಗಾಗಿ ನಮ್ಮ ಚಾನೆಲ್ಗೆ ಸಬ್ಸ್ಕ್ರೈಬ್ ಆಗಿ